शान्ताय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः। भागवतप्रिया भागवतसेवामवधारय। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहरणं कुन्तीसुतान् पालनम् एतद्भागवतं पुराणखचितं श्रीकृष्णलीलामृतम्। हरि ओं स्वस्ति। रामायणप्रिया रामायणसेवामवधारय। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालिनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णादिहरणं एतद्विरामायणम्। हरि ओं स्वस्ति। महाभारतप्रिया महाभारतसेवामवधारय। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। हरि ओं स्वस्ति। पञ्चाङ्गप्रिया पञ्चाङ्गसेवामवधारय। रुच्यास्पहुकीर्नवसोपसद्य मित्रं देवं मित्रधेयन्नो अस्तु अनुराधान् हविषा वर्धयन्तः शतं जीवेम शरदः सवीराः तदेव लक्ष्यं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदे तेङ्घ्रेगं स्मरामि। हरि ओं स्वस्ति। उपनिषत्प्रिया उपनिषत्सेवामवधारय। यद्वाग्वदं विचेतना निराश्री देवानां निषसादमन्त्रा चतुस्रवोर्जं ददेहपयां चक्पस्वदस्याः परमं जगाम देवीं वाजमजनयन्त देवास्तां विश्वरूपाः पशवो वदन्ति तानो मन्त्रशमोर्जं दुहानाथेनुर्वागस्मानुपदुश्रुतैतो चत्वारि वाक्परिपिता पदानि तानि विदुर्ब्राह्मणाये मनीषिणः गुहात्रीणीहितानीं गयन्ति तुरीयं वाचो मनुष्याः वदन्ति ससर्परेरामतिं भादमानान् बृहन्मिमाय जमदग्निदत्ता आसूर्यः सुदहिता तथा नश्रवो देवेष्वमृतमतुर्यं ससर्पैरपरत्तूयमेभ्यो दुष्टवः पाञ्चजन्यासु वृष्टिषु सा पक्ष्यानव्यमायुक्तदानायां मे परस्ति जमदग्नयो ददुः। हरि ओं स्वस्ति। उत्तरनीराजनप्रिया उत्तरनीराजनसेवामवधारय।